શું તમારે પણ ઉનાળામાં આટલા સરસ મોટા પાનવાળા અને ઊંચા તુલસીના છોડ જોઈએ છે? તો જ્યારે પાણી પાવ છો તુલસીને, ત્યારે આ શ્લોક ગાતા ગાતા તુલસીને પાણી પાવાથી તમારા છોડ પણ આટલા જ મસ્ત, સુંદર, મોટા પાનવાળા અને ઊંચા થશે. बृहस्पति ददातु। ॐ पयः पृथिव्यां पय औषधीपुपयो दिव्यन्तरिक्षे पयो धाः पयस्वतीः प्रदिशः सन्तुर्मयम्। ॐ विष्णोरराटमसि विष्णोः च प्रीष्णोर्विष्णोः शोरसि विष्णोर्ध्रुवोऽसि वैष्णवसि विष्णवे त्वा। ॐ अस्कन्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता ऋता देवता दित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता। ॐ चत्वारि शृङ्गातयो अस्य पादा द्वे शीरिषि सप्तहस्तासो अस्य त्रिधा बन्धो वृषभोरोरवीति महो देवो मर्यात् आविवेश। नमः शम्भवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवकराय च। अदितिद्योरदितिरन्तरिक्षम् अदितिं माता स पिता स पुत्र विश्वे देवा अदितिः पञ्चजना अदितिजातमदितिजनित्वम्। दीर्घायुत्वाय बलाय वर्चसे सुप्रजात्वाय सहसा अतो जीव शरदः शतम्। यो शान्तिरन्तरिक्षदं शान्ति पृथिवी शान्तिरापः शान्ति लोकदयः सा विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वदुः शान्तिः।